आए हैं, बाकी जो भी आते हैं देख लेंगे, स्वागत करेंगे। श्रीशैलेशदयापात्रं धी भक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्थलितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्गीता भाष्य चतुर्थः अध्यायः, तत्र 28 श्लोकः। 28 पर्यन्तम् अभूत्, न 26 अभूत्, 27 श्लोकः। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। केचन इंद्रिय संयम अग्नौ इंद्रियाणाम् आहुतिं यच्छन्ति, नाम इंद्रिय निग्रहे एव तल्लीनाः भवन्ति। केचन विषयान् इंद्रियाग्निषु जुह्वति, नाम विषयत्यागं कुर्वन्ति इति प्रोक्तम्। सोऽपि त्यागः एव, विषयत्यागोऽपि त्याग एव, इन्द्रियाणां संयमनमपि एकः त्यागः एव। एतेषां त्यागेन विना वयम् आत्मसाक्षात्कारं परमपुरुषयोगं न प्राप्तुं शक्नुमः इति च उपपादितम्। सिद्ध जी वीडियो में आइए। परमन्ये सर्वाणि इंद्रियकर्माणि प्राणकर्माणि च अपरे। अन्ये केचन ज्ञानदीपिते संयमयोगाग्नौ सर्वाणि इंद्रियकर्माणि प्राणकर्माणि च जुह्वति। आत्मसंयमः नाम मनस्संयमः, मनसः संयमनं कुर्वन्ति, नियमनं कुर्वन्ति। तेन किं भवति चेत् मनस्संयमनं कृत्वा तादृश मनस्संयमनरूप अग्नौ इंद्रियकर्माणि सर्वाणि अपि आहुतिं यच्छन्ति, प्राणकर्माणि अपि सर्वाणि आहुतिं यच्छन्ति। नाम कोऽर्थः, इंद्रिय संबंधी कार्येषु न प्रवृत्ताः भवन्ति, संयमनं कुर्वन्ति। मनस्संयमनं कृत्वा इंद्रियाधीन कार्येषु प्रवृत्ताः न भवन्ति। इंद्रिय जहां जहां खींचेगा वहां जाने नहीं देते हैं, उसको मन से, अंतर इंद्रिय से खींच के निग्रह कर देते हैं, नियंत्रण कर देते हैं, कंट्रोल में रख देते हैं। इंद्रियों का जो आहार है उसमें जाने नहीं देना, उसको नियमन में रखना, वो भी एक त्याग है। तत् सह त्यागः आहुतिः कुत्र भवति इति चेत् आत्मसंयमयोगाग्नौ भवति। सर्वम् आहुत्यादिकम् अग्नौ एव भवति।
कीदृश अग्नौ कस्य आहुतिः इत्याकारकः विवेकः अस्माभिः प्राप्तव्यः। तादृशं विवेकमेव भगवान् श्रीकृष्णः अत्र अर्जुनम् उद्दिश्य निमित्तं कृत्वा अस्मत्कृते उपदिशति। वदति यदि भवान् परमपुरुषस्य साक्षात्कारम् इच्छति, अध्यात्ममार्गगामी भवितुम् अभिलषति, प्राप्तस्य जन्मनः कृतार्थतां सार्थकताम् अवाप्तुम् इच्छति, तर्हि योगः अपेक्षितः, अग्नौ त्यागः अपेक्षितः, आहुतिप्रदानम् अपेक्षितम्। किं कर्तव्यम्? तत् सर्वं दर्शयति। केचन प्राणकर्माणि इन्द्रियकर्माणि च मनस्संयमयोगाग्नौ आहुतिं यच्छन्ति। प्राणकर्मों का कहाँ भी बाहर उपयोग करना ये नहीं, अग्नि में आहुति देना। कहां पर? आत्मसंयम योगाग्नौ। देखिए, प्राणशक्ति परान्नः इत्येवं रूपेण उच्यते। प्राणशक्त्या एव वयं पूर्णरूपेण जाग्रताः भवामः, शक्तिमन्तः भवामः, समर्थाः भवामः। प्राणायामादिकं विभिन्न आयामेषु प्राणायामादिकं कृत्वा वयं चैतन्यं प्राप्नुमः, सामर्थ्यं प्राप्नुमः। प्राप्तस्य सामर्थ्यस्य न हि भौतिक सुख भोगादिषु उपयोगं कुर्मः। भौतिक सुख योगादिषु भोगादिषु उपयोगादिकं तु लौकिकाः कुर्वन्त्येव। अध्यात्ममार्गे विद्यमानैः प्रत्येकः अपि अध्यात्ममार्गी भवितुमर्हति यदा सः त्यागं करोति तदा। ज्ञायते? अतः स्पष्टयन्ति, प्राणकर्माणि भोगे उपयोगं करोति चेत् तद्भवति। आपको मालूम है, हम बहुत अच्छी तरह से प्राणायाम करते हैं और विभिन्न आयामों में प्राणायाम, भस्त्रिका प्राणायाम, कपालभाति प्राणायाम और कुंभक प्राणायाम, ये सभी अलग अलग प्राणायाम करेंगे तो अंदर में एक चैतन्य ऊर्जा उत्पन्न होता है, सामर्थ्य आता है, कोई भी काम हम कर पाएंगे। परंतु उस कोई भी काम कर पाएंगे ऐसा समझते हुए हम उसको लौकिक कार्य में उपयोग करेंगे, भोग में उपयोग करेंगे तो नष्ट हो जाएगा। तादृश इंद्रिय कर्माणि अपि प्राणकर्माणि अपि यदि येषः आत्मसंयम योगाग्नौ आहुतिं यच्छति, मनस्संयमने, आत्मसंयमने, मनसः नियंत्रणे यदि तादृश सामर्थ्यस्यापि उपयोगं करोति तदानीमेव त्यागः भवति। अन्यथा तादृश व्यायामादिना सामर्थ्यादिकं तु अस्मत्कृते आयात्येव। प्राणायामादि योगेनापि अस्मत्कृते सामर्थ्यम् आयात्येव, शक्तिः आयात्येव। आगतां शक्तिं न हि भोगसुखादिषु उपयोक्तव्यम्, अपि तु तस्य आहुतिरूपेण दानं कर्तव्यम्, नाम अध्यात्मयोगे विनियोक्तव्यम्। आत्मसंयमने तस्य उपयोगः कार्यः। अतः आत्मसंयमयोगाग्नौ प्राणकर्माणि केचन जुह्वति। अतः वदन्ति यत् ज्ञानदीपिते आत्मसंयमयोगाग्नौ तदपि। आत्मसंयमन योगम् इत्यत् किम्? आत्मनः मनसः नियन्त्रणकरणरूप अग्निः। तदपि अग्निः कीदृशी इति चेत् ज्ञानदीपिता अग्निः। ज्ञानदीपिता अग्निः इति चेत् बुद्धि से अच्छी तरह से जानते हुए मनसः मन का नियंत्रण रूप अग्नि में
प्राण कर्मों का और इंद्रिय कर्मों का आहुति प्रदान करना। तदेव एषः उपपादयति। अथवा ज्ञानदीपिते आत्मसंयम योगाग्नौ मनसा इंद्रिय प्राणानां कर्म प्रवणता निवारणे प्रयतन्ते। मनसा इंद्रिय प्राणानां, इंद्रिय अत्यंत अत्यंत पूर्ण रूप में सामर्थ्यशाली है तो काम में लग जाते हैं। प्राण शक्ति भी बहुत जोरदार हो गया तो भी काम में लग जाते हैं। काम में लग गए तो काम के आधार से उसमें प्रवृत्ति ज्यादा हो जाएगा। उसमें नहीं होना है। क्या करना है? मनस्संयमने नियंत्रण कर्तव्यम। यथा लौकिक कार्यादिषु, लौकिक सुख भोगादि कार्यादिषु, लौकिक सुख भोगस्य कृते कारणभूत कार्यादिषु, हमारा आजकल भी वही हो रहा है। हम इतना सामर्थ्यशाली हो जाते हैं, बाद में क्या करते हैं कि लौकिक सुख साधन संपत्ति का साधना के लिए हमारा पूरा प्रयास को लगा देते। तो लगा दिया तो वो मिलेगा ही, मिल गया तो उसका उपयोग करने लगेंगे तो बिगड़ जाते हैं। अतः स्पष्टयन्ति मनसा नियंत्रणं यद् वर्तते खलु तन्नियंत्रण रूप अग्नौ तस्य आहुतिः कार्या। अतः इंद्रिय प्राणानां कर्म प्रवणता निवारणे, कर्म मुख्यं नास्ति, कर्मैव प्रधानम् इत्येवं रूपेण कृत्वा तत्र पूर्ण रूपेण ये तस्य इंद्रिय प्राणादीनां कर्मणां योजनां करोति चेत् साधन संपत्त्यादिकम् अभिवर्धितं भवति। तदभिवर्धितं भवति चेत् तत् साधन संपत्त्यादि उपयोगे प्रयोजने तद्भोगे यशः प्रवृत्तो भवति। अतः केचन एतादृश इंद्रिय प्राण कर्माणि यानि वर्तन्ते तानि आत्मसंयम योगाग्नौ आहुतिं यच्छन्ति। कर्म प्रवणता या वर्तते तस्मात् स्वां निवर्तयन्ति। अतः तन्निवारणे प्रयतन्ते केचन इति। तदपि सोऽपि एकः यज्ञः। कर्म प्रवणता निवारणमपि एकः यज्ञः। पश्यतु कियत्पर्यन्तं भगवान् श्रीकृष्णः कर्मणि ज्ञानाकारत्वस्य उपपादनं करोति। अतः अग्रे वदति द्रव्ययज्ञास्तपोयज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः। केचित् कर्मयोगिनः द्रव्ययज्ञाः न्यायतो द्रव्याणि आदाय देवार्चने प्रयतन्ते। केचित् दानेषु, केचित् यागेषु, केचिच्च होमेषु एते सर्वे द्रव्ययज्ञाः। केचित् तपोयज्ञाः कृच्छ चान्द्रायण उपवासादिषु निष्ठां कुर्वन्ति। योगयज्ञाश्च परे पुण्यतीर्थे पुण्यस्थानप्राप्तिषु निष्ठां कुर्वन्ति। इह योगशब्दः कर्मनिष्ठा भेदप्रकरणात् तद्विषयः। केचित् स्वाध्यायज्ञानपराः स्वाध्यायपराः स्वाध्यायाभ्यासपराः। केचित् तदर्थं ज्ञानाभ्यासपराः यतयः यतनशीलाः संशितव्रताः दृढसंकल्पाः। यज्ञः बहुविधः भवति। केचन द्रव्येण यज्ञं कुर्वन्ति, केचन ज्ञानेन यज्ञं
तपसा यज्ञं कुर्वन्ति, केचन ज्ञानेन अध्ययनेन यज्ञं कुर्वन्ति। एते सर्वेपि यतयः, यतनशीलाः, नियमनशीलाः, नियमनम स्वभाव। कुछ भी काम नियमन के बिना नहीं होगा। अपने को नियमन करेंगे तो ही हम कुछ कर पाएंगे और कुछ पा भी सकते हैं। नियमन नहीं है तो कुछ भी प्राप्त नहीं होगा। अतः यतयः एव दृढ़ संकल्पः, यतनम, यत्नः, नियमनशीलता। यतते प्रयत्नरतः भवति, नियमेन प्रयत्नरतः भवति, नियतरूपेण प्रयत्नरतः भवति, नियन्त्रणपुरस्सरं प्रयत्नं करोति, स एव दृढसङ्कल्पः भवितुमर्हति। अतः संकल्पितं प्राप्तुं शक्नोति। अतः स्पष्टयति केचन द्रव्ययज्ञाः द्रव्येण यज्ञं कुर्वन्ति, द्रव्येण आहुत्यादिकं कुर्वन्ति, द्रव्येण दानधर्मादिकं कुर्वन्ति, द्रव्येण देवतायाः अर्चनं कुर्वन्ति। पुष्पं, तीर्थं, जलं, श्रीगन्धः, वस्त्रम्, अक्षता, यज्ञोपवीतम् इत्यादिना भगवत्पूजादिकं करोति। सोऽपि यज्ञः एव। देवतोद्देशेन द्रव्यस्य त्यागः, द्रव्ययज्ञः। द्रव्यस्यैव अग्नौ आहुतिरूपेण अर्पणं कुर्वन्ति। घृतस्य, हविषः, अन्नादीनां, पायसस्य, औषधिद्रव्याणां, विभिन्नानां द्रव्याणां तत्तद्देवताम् उद्दिश्य तत्कृते आहुत्यादिकं यच्छति। सोऽपि यज्ञः। देवताम् उद्दिश्य द्रव्यत्यागं करोति। ब्राह्मणानां कृते दानं, साधूनां कृते दानं, दरिद्राणां कृते दानम्। अतएव उच्यते खलु दरिद्रनारायण यज्ञः इत्येवं रूपेण। जनार्दन सेवा, जनानां कृते सेवां करोति। वैद्यकीय सौलभ्यम् आयोजयन्ति, तदपि दानरूपेण यच्छन्ति। अक्षिदानादिकं भौतिक शरीर अंगांगादीनां दानादिकं कारयन्ति। सोऽपि दानादिकं, तदपि दानादिकं यज्ञः एव, दानमेव, द्रव्यत्यागः एव तत्रापि। तदर्थं धनसौविध्यम् अर्पयन्ति। अन्नदानं, धनदानं, पुण्यदानं, एवं रूपेणैव द्रव्यदानम् एवं रूपेण भवति। अतः एते सर्वेपि यज्ञाः द्रव्ययज्ञाः। केचित् कर्मयोगिनः द्रव्ययज्ञाः द्रव्याणि आदाय देवतार्चने अर्पयन्ति, प्रयतन्ते। द्रव्याणि अन्यायमार्गेण अर्जितानि न योग्यानि, अतः न्यायतः प्राप्तानि। अपना पसीना से कमाया हुआ पैसा से भगवान का अर्चना करना है। अपना पसीना से, प्रयत्न से, सन्मार्ग से कमाया हुआ धन, उससे दान धर्मादि करना है। मेरे पास ज्यादा आ गया, कुमार्ग से आ गया, उसको मैं कैसे भी निकाल लूंगा दान में, तद्दानं नास्ति। अतः स्पष्टयन्ति न्यायतः द्रव्याणि आदाय, न्यायमार्गेण द्रव्याणि आदाय। इदानीं बहवः तु अन्यायमार्गेण आगतस्यैव द्रव्यस्य दानादिकं कुर्वन्ति। तद्दानं नास्ति, तत्तु दुर्दानम्, अयोग्यदानं, व्यर्थदानं, तत् कार्याय अपि न भवति। अतः न्यायतः अर्जितम्, अत एव पश्यन्तु, न्यायतः अर्जितमेव धनं पूर्णरूपेण अस्मदीयं नास्ति। अस्मत्कृते यावदपेक्षितं तावदेव अस्मदीयम्, अन्यत् सर्वम् अधिकम् अन्येभ्यः योग्येभ्यः देयम्, तदेव दानम्। अतः न्यायतः द्रव्याणि आदाय देवार्चने प्रयतन्ते।
केचित् दानेषु केचित् यागेषु दानं कुर्वन्ति तस्य द्रव्यस्य न्यायतः प्राप्तस्य। एतत् यागं कुर्वन्ति यज्ञादिकं कुर्वन्ति न्यायतः प्राप्तस्यैव, अन्यायतः प्राप्तस्य न। केचित् होमेषु द्रव्येण तत्र उपयोगं कुर्वन्ति इति सर्वेपि इमे द्रव्ययज्ञाः। केचित् तपोयज्ञाः, तपसः एव कायक्लेशरूपं तपः, शरीरक्लेशरूपं तपः। चान्द्रायणं व्रतादिकं कुर्वन्ति, पिपीलिकाचान्द्रायणं, यवचान्द्रायणं, दण्डचान्द्रायणं, ऋषिचान्द्रायणम् इत्यादिरूपेण भिन्नभिन्नरूपेण कुर्वन्ति। तेन शरीरक्लेशः भवति। शरीरक्लेशम् अनुभूय क्रियमाणः कश्चन यागः एव अयं, यज्ञः एव, देवतार्चनमेव। इसलिए व्रत उपवासादिकं देवतार्चनम यज्ञः। नहीं तो व्रत कैसे यज्ञ होगा? व्रत से दुखी होते हैं, दुखी होते हुए भी उसको पूजा मानते हैं, उससे आनंद प्राप्त होता है, उससे कृतकृत्यता प्राप्त होती है, उससे अपना पाप मिट जाता है। अतः स्पष्टयन्ति अत्र तपोयज्ञाः कृच्छ्र चान्द्रायण उपवासादिना निष्ठां धारयन्ति। एकादशी आ गया तुरंत उपवास करो, श्रवण नक्षत्र आ गया करो, नवमी तिथि आ गया उपवास करो, चातुर्मास्यम् आगतं चान्द्रायण व्रताचरणं करो। भिन्न भिन्न रूपेण इतने होने के बावजूद भी कहीं कुछ गलती हो गया तर प्रायश्चित के रूप में व्रत करते हैं। उपवासादिकं करोति, चान्द्रायणादिकं करोति। तावत् किम् उपवासव्रतादिकं कुर्वन् जागरणमपि करोति। रात्रिपूर्णं जागरणं, रात्रिपूर्णं हार्देन मनसा जागरणं कुर्वन् भगवतः अनुसन्धानं सततं करोति। जपादिकं करोति, भजनादिकं करोति, नर्तनादिकं करोति, आराधनादिकं, उत्सवादिकं सर्वं व्रतरूपेण अनुष्ठानरूपेण अनुतिष्ठति। येषोऽपि यज्ञः एव। उत्सव ऐड कीजिए। वो नहीं है क्या? आउटसाइड ऑफ ऐसे कम फ्रॉम आउटसाइड ऐसे। तो उसको गोविंद भाई को मिलने को बोले। हाँ, उनको वो ईमेल आईडी वगैरह दे देंगे तो हो जाएगा। केचित् अतः वदन्ति अपरे तपोयज्ञाः कृच्छ्र चान्द्रायण उपवासादिषु निष्ठां कुर्वन्ति। सोऽपि यज्ञः। योगयज्ञास्तथा परे योगः सम्बन्धः, भगवत् सम्बन्धः, पुण्यक्षेत्रं पुण्यतीर्थं तत्र गत्वा तत्सम्बन्धं प्राप्नोति। चार धाम यात्रा किमर्थम्? केदारनाथ, बद्रीनाथ इत्यादि रूपेण विद्यमान पुण्यस्थानेषु गत्वा भगवत् सम्बन्धं प्राप्नोति। 6 धाम यात्रा, 108 धाम यात्रा, 7 नदी यात्रा, 7 सागर यात्रा इति भिन्न भिन्न रूपेण यात्रादिकं कृत्वा तत्र गत्वा तत्तत् स्थानादिषु विद्यमानं पावित्र्यं, योग्यता, ऊर्जा इत्यादिकं, भगवदूर्जा इत्यादिकं यद् वर्तते तादृश ऊर्जादिना सह सम्बन्धं प्राप्नोति। भगवत् सम्बन्धं तद्वारा अवाप्नोति, अध्यात्म सम्बन्धम् अवाप्नोति। अतः
योगयज्ञाः पुण्यतीर्थे पुण्यस्थानप्राप्तिषु निष्ठां कुर्वन्ति। पुण्यतीर्थं पुण्यस्थानं तत्र प्राप्नुवन्ति, तत्र आराधनं कुर्वन्ति, तदर्थं तत्र विद्यमानतीर्थेषु स्नानादिकं कुर्वन्ति, तदर्थं तत्र विद्यमानवृक्षादिषु अन्नपानादिष्वपि प्रसादादिष्वपि सम्बन्धं प्राप्नुवन्ति। तद्वारा स्वस्य धन्यतां प्राप्नुवन्ति। एते सम्बन्धं प्राप्नुवन्ति, अध्यात्मसम्बन्धं प्राप्नुवन्ति। एवं रूपेणापि केचन यज्ञादिकं कुर्वन्ति। ते च योगयज्ञाः। सद्गुरुसम्बन्धादिकं प्राप्तुमपि स्थानात् स्थानं गच्छन्ति। एते योगयज्ञाः। इह योगयज्ञाः, योगशब्दः कर्मनिष्ठा भेदप्रकरणात् तद्विषयः। अत्र योगशब्दः कुत्र योगः? कर्मणि योगः। तीर्थक्षेत्रेषु कर्म कर्तुं योगः, तपसि योगः, तपोरूपं कर्म तत्र योगः, तपोयज्ञाः। एवं रूपेण तत्र कर्मनिष्ठायामेव कर्मनिष्ठाया वर्तते, तद्विषये एव अत्र योगशब्दप्रयोगः प्रयुक्तः। प्रकरणात् सः अवगन्तव्यः इत्यर्थः। केचित् स्वाध्यायज्ञानयज्ञाः, केचन ज्ञानयज्ञाः। ज्ञानस्यैव यागं कुर्वन्ति, सर्वदा ज्ञानस्य उपदेशादिकं, ज्ञानस्य स्वयम् अवाप्तौ अपि अध्ययनादिकं कुर्वन्ति। ते ज्ञानयज्ञाः। स्वाध्यायज्ञानम् इति स्वस्य अध्यायः स्वाध्यायः। स्वस्य अध्यायः इति चेत् अध्यायो नाम शाखा। स्वस्य शाखा, तैत्तिरीयशाखा, पिप्पलादशाखा, जैमिनीयशाखा इत्यादि भवति खलु। सा शाखा स्वकीया शाखा। स्वस्य अध्यायः, तस्य अध्ययनं। स्वाध्यायप्रवचनाभ्यां न प्रमदितव्यम्। तत् सततं कर्तव्यम्। अध्ययनं प्रवचनम्, अध्ययनं प्रवचनम्। एतत् अध्ययनं प्रवचनमेव ज्ञानयज्ञः। केचन ज्ञानयज्ञे निरताः भवन्ति। स्वाध्यायपराः, स्वाध्याय अभ्यासपराः, केचित् तदर्थं ज्ञानाभ्यासपराः भवन्ति। एते सर्वेपि यतयः, यतनशीलाः। स्वां परिपूर्णरूपेण अन्येभ्यः नियन्त्रणं कृत्वा एतेष्वेव कार्येषु योजयन्ति, कर्मसु योजयन्ति। यज्ञादिषु स्वां योजयन्ति। एते एव कर्मठाः। यज्ञादिषु एव स्वां योजयन्ति, तत्रैव जीवनं पश्यन्ति। तस्मादेव सर्वम् इत्येवं रूपेण मत्वा एते भवन्ति। एते एव कर्मकाण्डिनः। शिक्षकाः सर्वेपि स्वस्य अध्ययने अध्यापने एव प्रवृत्ताः भवन्ति। एते स्वाध्यायज्ञानयज्ञपराः। सन्यासिनः साधवः काषायादिकं धृत्वा क्षेत्रादिषु पर्वतादिषु हिमालयादिषु तत्र गुहादिषु उषित्वा शरीर शोषणादिकं कुर्वन्तः, चान्द्रायणव्रतादिकं कुर्वन्तः निरताः भवन्ति। तेऽपि तादृशयज्ञादिषु निरताः एव। अतः एवं रूपेण बहुविधरूपेण एते दृढसङ्कल्पाः सन्तः यतनशीलाः शंसितव्रताः इति वदन्ति। व्रतस्य शंसां कुर्वन्ति, शंसां प्रशंसां कुर्वन्ति। चान्द्रायणस्य यः प्रशंसां करोति स एव चान्द्रायणं कर्तुं योग्यः। स एव चान्द्रायणं करोति अपि निष्ठया। एकादश्याः यः शंसां कर्तुं प्रशंसां कर्तुं योग्यः स एव एकादशी व्रते निरतो भवितुम् अर्हति।
यः प्रशंसां करोति तत्कृते एव तत्र दृढतापि आयाति, आत्मविश्वासोपि आयाति। कर्मकाण्डस्य निन्दां ये कुर्वन्ति ते कर्मकाण्डं कर्तुं नार्हन्ति, तत्र दृढसङ्कल्पाः भवितुं नार्हन्ति, तत्र लज्जाम् अनुभवन्ति, लज्जाम् अनुभूय बहिरायान्ति, सङ्कोचम् अनुभवन्ति। एवं सङ्कोचम् अनुभूयापि धनधान्यादि सङ्ग्रहार्थं तत्कार्यं कुर्वन्ति चेत् तेन कार्येण किमपि साफल्यं न प्राप्तुं शक्यते। अतः एते दृढसङ्कल्पाः शंसितव्रताः इति वदन्ति। स्वस्य अध्यायः, स्वशाखायाः अध्यायः अध्ययनं कर्तव्यं। तत्रापि आत्मविश्वासो नास्ति, प्रशंसां न करोति, स्वयं स्वतः खेदमनुभूय एव करोति, तर्हि तेन अध्ययनेन किमपि प्रयोजनं नास्ति। सः दृढसङ्कल्पः न इत्यर्थः। श्रीमद्भगवद्गीतायाः अध्ययनं कर्तुं प्रवृत्तः इति चेत् गीतायाः प्रशंसां कुर्वन्, गीतायां पूर्णरूपेण विश्वासं स्थापयन् यदि गीतायाः अध्ययनं करोति तर्हि सा गीता तत्कृते मार्गदर्शनं करोति, सा गीता तत्कृते फलाय भवति। अन्यथा तु अयं प्रयत्नः अपि निरर्थकः एव। अतः प्रत्येकस्मिन्नपि कार्ये दृढसङ्कल्पः अपेक्षितः, आत्मविश्वासः अपेक्षितः, परिपूर्णश्रद्धाविशेषः अपेक्षितः। अतः स्पष्टयन्ति, हे अर्जुन पश्यतु, इमे दृढसङ्कल्पाः शंसितव्रताः विभिन्नेषु यज्ञेषु निरताः, केचन द्रव्ययज्ञे निरताः, केचन तपोयज्ञे निरताः, केचन ज्ञानयज्ञे निरताः। शिक्षकाः शिक्षणस्य प्रशंसां कुर्वन्तः आत्मविश्वासेन तद्यज्ञे निरताः। द्रव्ययज्ञशीलाः, यजनशीलाः, कर्मकाण्डिनः आत्मविश्वासेन तत् प्रशंसां कुर्वन्तः तत्कार्ये निरताः, ते त्यागिनः। धनकनकादि अर्जनार्थं तत्र ते नियुक्ताः न, कियत् प्राप्नुयुः, प्राप्य वा किं कुर्युः। सन्यासिनः विभिन्नेषु व्रतादिषु निरताः, सार्वकालिकरूपेण आवर्षं यस्मिन् कस्मिन्नपि व्रते एव भवन्ति ते। चान्द्रायण व्रते, तत्रापि भिन्न भिन्न विभागेषु, उपवासादिषु, निरशनासिषु, एकठाणा, एकवारं भोगः, भोजनम् इत्यादिषु निरताः सन्तः ते यजनशीलाः, तेपि यज्ञे एव रताः। अतः हे अर्जुन, एवं रूपेण यज्ञशीलः एव जयं प्राप्तुं शक्नोति। यदि त्वयि त्यागः अस्ति तर्हि त्वम् एतस्मिन् युद्धरूपे यज्ञे नियुक्तो भव, अन्यथा तु मा इत्यभिप्रायः। भवति चेदपि साफल्यं न प्राप्तुं शक्नोति। अतः स्पष्टयति, तेनापि सन्तोषो न भवति। इतोपि यज्ञप्रकारः बहवः लोके चलति, तदुपपादयति। अपाने जुह्वति प्राणं, प्राणे पानं तथा परे, प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः, अपरे नियताहाराः, प्राणान् प्राणेषु जुह्वति। सर्वेप्येते यज्ञविदः,
क्षपितकल्मषाः। हे अर्जुन, द्रव्य यज्ञ, ज्ञान यज्ञ, तपो यज्ञ इत्यादि रूपेण विद्यमानं यद् यज्ञादिकम् अत्र आलोकयति तद्विना अन्यान्य विधमपि यज्ञादिकं बहवः आचरन्तो वर्तन्ते, तदपि पश्यतु इत्युपपादयति। भवतां परितः एव सर्वं वर्तते, भवतां केवलं दर्शन योग्यतामेव अहं जाग्रतं करोमि। दर्शन योग्यता आयाति चेत् सर्वं द्रष्टुं शक्नोति, योग्यता नागता चेत् पुरतः भवति चेदपि अवगन्तुं न प्रभवति। अतः स्पष्टयति, सामने ही है आपके। भाष्यं पश्यतु। अपरे कर्मयोगिनः प्राणायामेषु निष्ठां कुर्वन्ति, ते च त्रिविधाः पूरकरेचककुम्भकभेदेन। अपाने जुह्वति प्राणं इति पूरकः, प्राणे अपानं इति रेचकः, प्राणापानगतिरुद्धा प्राणान् प्राणेषु जुह्वति इति कुम्भकः। प्राणायामपरेषु त्रिषु अपि अनुषज्य ते नियताहाराः। द्रव्ययज्ञप्रभृति प्राणायामपर्यन्तेषु कर्मयोगभेदेषु स्वसमाहितेषु प्रवृत्ताः एते सर्वे सहयज्ञैः प्रजा सृष्ट्वा इति अभीतमहायज्ञपूर्वक नित्यनैमित्तिककर्मरूपयज्ञविदः तन्निष्ठाः तत एव क्षपितकल्मषाः। अपरे नियताहाराः महान्वयी है। आहार नियंत्रित हो जाता है, भोजन का नियंत्रण करना जो है वो भी एक यज्ञ है। भोजन का जितना आता है उतना अंदर करना, उसको हम यज्ञ समझते हैं, तो वो यज्ञ नहीं है, क्योंकि उसमें त्याग है ही नहीं, उसमें स्वार्थ है। और जितने खाए जितने लिए क्या उतने पूरा यहां पड़ा है क्या, सब निकल जाता है। यावत् पोषक तत्वम् अपेक्षितं तावदेव शरीरं स्वीकरोति, अन्यत् सर्वं निस्सारयति। आज इस समय में जितना पोषक तत्व मेरा शरीर के लिए योग्य होगा उतना ही वो शरीर स्वीकार कर पाता है। थोड़ा ज्यादा स्वीकार किया तो भी शरीर थोड़ा जाड़ा हो जाता है, पेट बढ़ जाता है। और उससे भी ज्यादा अंदर करे तो भी उसके अंदर रहेगा नहीं, सब निकल जाता है। सर्वं निर्गच्छति, तर्हि किमर्थं एतावत् उपात्तव्यम्? अतः आहारे नियन्त्रणम् अपेक्षितम्। नियताहाराः, आहार से नियंत्रणं कथं कर्तव्यं? भूख तो लगता है ना, सुबह से शाम तक भूख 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 भूख, बुभुक्षा बुभुक्षा बुभुक्षा। आहार नियंत्रणं प्राणायामेन भवति। कोऽयं प्राणायामः? यत् रेचक पूरक कुंभक रूपः प्राणायामः। तत्करोति चेत् आहारे नियन्त्रणं भवति। आहारे नियन्त्रणकरणेन किं साधितमिति चेत् यावदपेक्षितं तावदेव स्वीकर्तुं योग्यता आपादिता। नहीं तो भूख चलता ही रहता है। दो विषय है, एक नींद और एक भोजन। ये दोनों को डेवलप भी कर सकते हैं, नियंत्रण में भी रख सकते हैं। जितना ज्यादा निद्रा करना है उतना हम बढ़ा सकते हैं। आज 6 घंटा, कल 7 घंटा, परसों 8 घंटा, बाद में 10 घंटा, बाद में 12 घंटा, 12 घंटा के बाद भी फिर बीच में 1-2 घंटा का आराम, तो 14 घंटा, 18 घंटा तक भी
कुछ लोग तो एक एक दिन दो दो दिन सोते रहते हैं। कितना डेवलपमेंट किया उन्होंने, देखो सिद्धि है। किया होगा। हाँ, इसमें कितना प्रयत्न किए होंगे। यदि नियन्त्रणं करोति तर्हि तदपि सः स्वनियन्त्रणे स्थापयितुं शक्नोति। यावद् अपेक्षितं तावदेव निद्रादिकं कर्तव्यम् इति नियमं करोति चेत् तत् मन्दं मन्दम् अल्पं कृत्वा घण्टाचतुष्टयपर्यन्तमपि आगन्तुं शक्नोति। ततोऽप्यल्पं करोति चेत् कदाचित् व्याध्यादिकं समागच्छेत्, तदपि कर्तुं समर्थाः योगिनः। घण्टाद्वयमेव निद्रादिकं कुर्वन्ति, तदपि योगनिद्रारूपेण भवन्ति। कदा निद्रां कुर्वन्ति इत्येव न ज्ञायते। एवं रूपेण अपि समर्थाः वर्तन्ते। तत्सर्वम् अभ्यासयोगेन, प्रैक्टिस बाय प्रैक्टिस, अभ्यासः क्रियते चेत् भवति। अभ्यास से नींद को बढ़ा भी सकते हैं, नींद को कम भी कर सकते हैं। अभ्यास से आहार को इतना ऊपर ले भी जा सकते हैं और इतना कम भी कर सकते हैं। अष्टौ ग्रासा मुनेर्भक्ष्याः द्वादशारण्यवासिनाम् इत्यादि नियम कैसे आया? प्रैक्टिस से, अभ्यास से आया। आहार नियंत्रणं करोति खलु, नियमितम् आहारं भुङ्क्ते खलु, सोऽपि एकः त्यागः एव, सोऽपि एकः यज्ञः एव। नियताहाराः यज्ञादिकं कुर्वन्ति। कथम् इति चेत् रेचकपूरककुम्भकादिना किं कुर्वन्ति? प्राणम् अपाने जुह्वति, अपाने प्राणं जुह्वति। तदेव पश्यतु, कर्मयोगिनः प्राणायामेषु निष्ठां कुर्वन्ति, प्राणायामेषु रेचकपूरककुम्भकादिषु निष्ठां कुर्वन्ति। अतः तत्सम्बन्धि प्राणायाम संबंधी व्यायामादिकमेव कुर्वन्ति। कपालभाति, उज्जैः प्राणायाम, भस्त्रिका प्राणायाम इत्यादिकं कुर्वन्तः। तत्र किं भवति इति चेत् तद्वदति। ते च त्रिविधाः पूरकरेचककुम्भकभेदेन अपाने जुह्वति प्राणम्, अपाने प्राणं जुह्वति। अन्वयः, अपाने प्राणस्य जुह्वति, होमं करोति। इति चेत् सः कः इति चेत् पूरकः, पूरणं करोति। प्राणे अपानं करोति इति चेत् रेचनं करोति, बहिर्निस्सारयति। प्राण अपान ये दोनों का गति जो है उसको रुद्धवा, प्रतिबंधन करत्वा बंद कर देते। न प्राणः नापि अपानः, नाम रेचकः अपि न पूरकः अपि न, बीच में वायु को रखे बंद कर देते हैं। जाने भी नहीं देते हैं, आने भी नहीं देते हैं। तदानीं प्राणापान गतिः रुद्धवा बंधनं कृत्वा प्राणान् प्राणेषु जुह्वति। वहां पर केवल प्राणवायु ही है, प्राणवायु में ही प्राणवायु को ही होम कर देते हैं। नाम कुंभकं करोति, पूर्ण रूपेण तस्य वायोः प्राणवायोः तत्रैव नियन्त्रणं करोति, तत्र अन्यत् किमपि नास्ति। अतः प्राणान् प्राणेषु जुह्वति। कुंभकं करोति, कुंभकः अपि एकः त्यागः, रेचकोऽपि एकः त्यागः, पूरकोऽपि एकः त्यागः, कुंभकोऽपि एकः त्यागः, एकः यज्ञः, एकः देवता आराधन विशेष रूपः। यह भी एक यज्ञ है। यज्ञ देव पूजायाम भगवान का आराधना ही है। गति रुद्ध्वा प्राणान् प्राणेषु जुह्वति इति कुंभकः एतेषु त्रिषु प्राणायामेषु प्राणायाम परेषु त्रिषु अपि प्राणायाम परायणाः एते त्रयः अपि आहारे नियताः भवन्ति, नियन्त्रणं स्थापयन्ति। कुत्र? आहारे, अन्नपानादिषु। यद्यद् आयाति तत् सर्वं
यथेष्टं न भुञ्जन्ते यावदपेक्षितं यदपेक्षितं यदत्यन्तम् अल्पप्रमाणेन अपेक्षितं तावदेव स्वीकरणे एते नियताः भवन्ति। यावत्पर्यन्तं प्राणायामादिकं कर्तुं न शक्नुवन्ति तावत्पर्यन्तम् एतादृशं सामर्थ्यमेव नायाति। बहुत लोगों को उपवास आदि करने में बहुत तकलीफ होता है, क्योंकि वो प्राणायाम में प्रैक्टिस नहीं है, अभ्यस्त नहीं है। उसका अभ्यास में हो जाता है। साधुओं को, ब्राह्मणों को, व्रतियों को ये सब प्रैक्टिस है, इसके बिना पूजा भी नहीं चलती है ना। अतः प्राणायामादिषु निरताः, संध्यावंदनादिषु निरताः, भगवद उपासनादिषु निरताः ये वर्तन्ते ते स्वतः एव नियताहाराः भवन्ति। एते सर्वेपि कर्मयोगिनः। नियताहाराः प्राणान् प्राणेषु जुह्वति। एते सर्वेपि नियताहाराः द्रव्ययज्ञ प्रभृति प्राणायाम पर्यन्तेषु कर्मयोग भेदेषु स्वस्व समाहितेषु प्रवृत्ताः। एते द्रव्ययज्ञास्तपो यज्ञाः वहां से शुरू करके यहां तक जो है वो सभी एक एक यज्ञ में प्रवृत्त है। तेषां सर्वेषां कृतेपि आहत्य एते सर्वेपि यज्ञविदः। एते सर्वेपि यज्ञविदः। कृतेन यज्ञेन स्वकीयः कल्मषः क्षपितः भवति। मैं प्राणायाम करूंगा तो अंदर रहने वाला मेरा पाप ही वहां मिट जाएगा। आहार में नियंत्रण रखूंगा, मेरा मलबद्धता इत्यादि भी जो भी व्याधि है, कल्मष है, वो सब दूर हो जाता है। यावत् पर्यन्तम् अत्रैव विद्यमान शारीरक मल प्रक्षेपे ये तस्य कृते योग्यता नास्ति तावत् पर्यन्तम् अध्यात्म कल्मषादिकं कथं गच्छति। इसलिए आहार शुद्धौ सत्व शुद्धि इत्युक्तम्। शुद्ध आहार आएगा तो वो आहार ही उनको ऐसा कार्य में प्रेरणा देने में सहयोग करेगा, नहीं तो नहीं। प्रेरणा तो यद्यपि मनसः कार्यं तथापि शरीरस्य ग्रन्थ्यादिषु अन्नरसादिकं प्राप्नोति चेदेव खलु प्रेरणा। तद अन्नरसादिकं सात्विकं चेत् सत्वप्रेरणा याति, सात्विकी प्रेरणा याति, सात्विकं कर्म करोति। अतः स्पष्टयन्ति अत्र एवं प्रवृत्ताः एते तत्र तृतीये अध्याये उक्तं खलु सह यज्ञाः प्रजाः सृष्ट्वा इत्येवं रूपेण तदपि उद्धृत्य दर्शयन्ति भाष्यकाराः। इति सहयज्ञैः प्रजाः सृष्ट्वा इति अभिहित महायज्ञपूर्वक नित्यनैमित्तिक कर्म। सहयज्ञैः भगवान् प्रजानां सर्जनम् अकरोत्, केवलं प्रजानां सर्जनं नाकरोत्, यज्ञैः सह प्रजानां सर्जनम् अकरोत्। यज्ञैः सह इति चेत् नित्यनैमित्तिक प्रायश्चित्तादिरूपं निखिलम् एतत् सर्वमपि द्रव्ययज्ञः, ज्ञानयज्ञः, तपोयज्ञः, प्राणायामरूपयज्ञः, एतत् सर्वोऽपि यज्ञः। येभिः सर्वैः सहैव खलु भगवान् प्रजानां समेषां सर्वेषां सृष्टिमकरोत्। आपका सर्जन मैं कर दिया हूं, आपके साथ ये यज्ञ को भी सृष्टि किया हूं। उस यज्ञों को आप देखिए, उसके साथ आप जुड़ जाइए। इत्यतः एव खलु सः तत्सर्वं सृष्टवान्। अर्थात् महायज्ञ पूर्वक नित्य नैमित्तिक कर्म रूप यज्ञ विदः तन्निष्ठाः, तत्र निष्ठाः, तन्निष्ठाः, यज्ञनिष्ठाः, महायज्ञादिषु निष्ठाः। यज्ञनिष्ठाः अतः एव यज्ञेन
क्षपितकल्मषाः, जिसके पास यज्ञ का संबंध है वो अपने कल्मषों से बाहर आ जाता है। अतः यज्ञ क्षपितकल्मषाः तथैव क्षपितकल्मषाः एते सर्वेपि यज्ञक्षपितकल्मषाः। अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदः यज्ञक्षपितकल्मषाः। अस्तु, अग्रे 31 श्लोकः तत् आलोकयामः।